व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रत भिन्नस्फटिक रुचिरे पुंडरीके निषण्णः अम्लानश्रीरमृत विशदैरंशभिः प्लावयन् माम् आविर्भूयात् धनक महिमा मानसे वागतीश कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्ये व्याख्याने। पूर्व दिने सरूपणाम् एक शेषे विभक्तौ इति सूत्रस्य व्याख्यानं संजातम्। अद्य वृद्धो यूना तल्लक्षणश्चेदेव विशेषः इति सूत्रस्य व्याख्यानं वर्तते। एतदपि सूत्रम् एक शेष विधायकं भवति। एक शेष विधायकानि यानि सूत्राणि सन्ति एतेषां समेषां सूत्राणां तत्र नियमसूत्रत्वेन गणना भवति। यतो हि एतानि सूत्राणि कस्यचित् अपूर्वस्य विधानं न कुर्वन्ति अपितु प्राप्तेषु या अथवा प्राप्तयोः तत्र एकं विहाय अन्यस्य लोपं कुर्वन्ति। किन्तु विधानम् अत्र तु एकः शिष्यते एक एव शिष्यते नान्य या नान्यः एवं रूपेण एतस्य एव कारणे सामान्यरूपेण तु नियमसूत्रता भवति किंतु अर्थतः विधि सूत्रता कदाचित् आगच्छति एक एव शिष्यते अर्थात अन्ये लुप्यन्ते। तेषां अन्येषां लोप विधायकं किमपि अन्यत् सूत्रं नास्ति। एतानि एव एकशेष बोधकानि सूत्राणि तेषां वा लोपं कुर्वन्ति इति कृत्वा लोप विधायकत्वेन एतेषां विधि सूत्रं कदाचित् सिद्ध्यति। भाष्यकारः सामान्यरूपेण तत्र एकशेष विषये व्यक्तिपक्षे अथवा यदा तन्त्रं न स्वीकृतं तस्मिन् पक्षे एकशेषपक्षं स्वीकरोति कदाचित् प्रत्याख्यात्यपि। किन्तु भाष्यानुसारेण यद् व्याख्यानम् अवलोक्यते तद्वस्तुतः भाष्यकारः तत्र एक शेष पक्षम स्वीकृत्येव कदाचित पक्षांतरे तथा स्थिति बहुत बढ़ेत किंतु एक तरफ पक्षेण लक्ष्य सिद्ध पक्षांतरेण दोषदानम अनुचितम इति मत्वा एतानि सूत्राणि सामान्यतया प्रत्याख्यातानि न भवन्ति इति वक्तुं शक्यते। वृद्धो यूना तल्लक्षणश्चेदे विशेषा इति सूत्रस्य किं तात्पर्यम्? अत्र वृद्धशब्दः तत्र त्रिषु स्थानेषु प्रयुज्यते। तत्र वृद्धशब्दः वयसि विषये वयसा कश्चन वृद्धा भवति कश्चित् युवा भवति कश्चित् शिशु भवति प्रौढो वा भवति अथवा वृद्धविषये एतस्य प्रयोगः भवति। यस्याचावस्तद् वृद्धमिति वृद्धसंज्ञापि भवति तस्मिन् विषयेपि वृद्ध इति प्रयोगः भवति।
एवमेव अन्यत्रापि सापेक्षतया वृद्धता भवति। वृद्ध इति पदेन तत्र युवेतरः कश्चन तत्र षष्टिवर्षीयः सप्ततिवर्षीयः अशीतिवर्षीयः एव रूपेण तथा विधानं भवति वयसः। किन्तु यदा वृद्धसंज्ञा विषये उच्यते तर्हि तस्मिन् विषये वृद्ध इति पदेन यस्याचामादिस् वृद्धिस्तद्वृद्धम् इति रूपेण तत्र वृद्धसंज्ञा कृता वर्तते। सापेक्षतया भी वृद्धता भवति। यदा कश्चन विंशति वर्षीय कश्चन अष्टादश वर्षीय अष्टादश वर्षीय सह विंशति वर्षीय वृद्धा भवति तो सापेक्षत्वेनापि वृद्धता भवति। अत्र वृद्धपदेन कस्य ग्रहणम् इति जिज्ञासा भवति। एतस्मिन् विषये कैयटेन उक्तं भ्रातृपित्रौ स्वसृधृभ्याम् इति सूत्रे यद्यत् तस्मिन् व्याख्यानविषये तस्य चर्चा भविष्यति। किन्तु तथापि अत्र यतोहि सूत्रस्य व्याख्यानमिति कृत्वा कृत्यते तत्र कैयटः कथयति यत् पूर्वाचार्य कृते व्याकरणे अपत्यम अंतरहितम वृद्धम इति पौत्र प्रप्रतेः अपत्यस्य वृद्ध संज्ञा कृता। अर्थात पौत्र प्रप्रतेः अपत्यस्य अर्थात यह मुख्य जना तस्य यत् अनंतरापत्यम यच्च गोत्रापत्यम् पौत्र प्रभृति गोत्रम् इति कृत्वा पौत्रः गोत्र प्रत्ययः भवति गोत्रापत्यम् भवति। एवं यः मुख्यः पुमान् सोऽपि वृद्धसंज्ञकः यः अनन्तरापत्यम् सोऽपि वृद्धसंज्ञकः यश्च गोत्रापत्यम् सोऽपि वृद्धसंज्ञकः। अतः प्रभृति इत्युक्तं पौत्र प्रभृति फलतः अत्र एतेषां वृद्धसंज्ञा भवति। तस्यैव वृद्धस्य अत्र वृद्धयूना इति सूत्रे ग्रहणं वर्तते। जीवति तु वंशे युवा इति सूत्रेण युवसंज्ञा कृता वर्तते। अतः युव प्रत्ययान्तः अत्र यूना इति शब्देन लक्ष्यते। अतेव तल्लक्षणः चेत् तल्लक्षण इत्यस्य किं तात्पर्यम्। तल्लक्षणः इत्यनेन कस्य ग्रहणं भवति तु सः गोत्रप्रत्ययः युवप्रत्ययश्च लक्षण निमित्तम यस्य इति तल्लक्षण अर्थात गोत्र प्रत्यय गोत्र प्रत्यय इत्यस्य तात्पर्यम् गोत्र प्रत्ययान्तर पौत्र प्रतिगोत्रम् यथा गर्गस्य गोत्रापत्यम् गार्ग्यः एवं रूपेण गोत्रापत्यम् युवापत्यम् तो गोत्र प्रत्ययांतः यह भवेत् तो गोत्र प्रत्यय युव प्रत्यय तो सः गोत्र प्रत्यय युव प्रत्यय लक्षणं निमित्तं यस्य अर्थात् सः शब्दः यस्य एकशेषः क्रियते तत्र एकः गोत्र प्रत्ययांतः अपरश्च युव प्रत्ययांतः भवेत् चेत्
तयोर मध्ये एव एकशेष विधान क्रियते अन्यत्र न क्रियते इति तात्पर्य। तत्र तल्लक्षणः युवः यूना सह चेत चेत इत्यत्र यदि इत्यर्थे चेत इति शब्द तल वृद्धो यूना सह कथितः वृद्धः एव शिष्यते। एतदपि अत्र अवलोकनीयं भवति स्वरूपाणां शेष व्यक्तौ अत्र एक विभक्तौ एक शेषः इत्यस्य अनुवृत्ति अत्रापि भवति। स्वरूपाणां शेष विभक्तौ एक विभक्तौ इत्यस्यापि अनुवृत्तिर्भवति एवमेव एक शेषः इत्यस्य तु अनुवृत्तिर्भवत्येव सर्वत्र। तेन एतस्य सूत्रस्य अर्थः निष्पद्यते यत् यूनः सह उक्तौ गोत्रं शिष्यते युव गोत्रयु प्रत्यान्त मात्रं मात्रकृतं चेत् तयोः कृत्स्नं वैरूप्यं स्यात्। विशेषः इत्यस्य वैरूप्यम् इत्यर्थः अर्थात् यद् वैरूप्यम् उभयोः दृश्यते तत् प्रकृतिकृतं न भवेत् अपितु प्रत्ययकृतं भवेत्। यः विशेषः तल्लक्षणः अर्थात् गोत्र प्रत्ययकृतः युव प्रत्ययकृतः तत्र विशेषः स्यात् प्रकृतौ समानरूपता स्यात् इति तात्पर्यम्। यथा उदाहरणं भवति गार्ग्यश्च गार्ग्यायणश्च अत्र गर्गस्य गोत्रापत्यं गार्ग्यः गर्गस्य युवापत्यं गार्ग्यायणः ययोः सूत्रेण अत्र गोत्रप्रत्ययान्तात् गार्ग्यशब्दात् अत्र फक् प्रत्यये कृते सति अत्र गार्ग्यायण इति रूपं सिद्ध्यति। येन गार्ग्यस्य गार्ग्यायणस्य यत्र पश्यति तावत् अत्र प्रकृतेः भेदः नास्ति। गर्ग इति प्रकृतिः गार्ग्य इति शब्देपि वर्तते गार्ग्याण इति शब्देपि वर्तते अतः तयोर्भेदः नास्ति। किन्तु एकत्र गोत्रप्रत्ययकृतभेदः गार्ग्यः इत्यत्र एकत्र युव प्रत्ययकृतभेदः गार्ग्याणः इत्यत्र परतः तल्लक्षणश्चेदे विशेषः अत्र विशेषः वैरूप्यं तल्लक्षणः अर्थात् प्रत्येक तत्र गोत्रप्रत्यय गोत्रप्रत्ययेन तत्र वैलक्षण्यं वर्तते युव प्रत्ययेन तत्र वैलक्षण्यं वर्तते अतः उभयोः अत्र यः वृद्धः वृद्धः नाम गोत्रप्रत्ययन्तः सः शिष्यते तेन तत्र अत्र गार्ग्यौ इति भवति गार्ग्यस्य गार्ग्यणस्य इत्यत्र चेत् अत्र वृद्धः इति शब्दस्य ग्रहणं न क्रियते तर्हि गर्गश्च गार्ग्यायणौ च गार्ग्यायणश्च अत्रापि एकशेषः स्यात् अतः वृद्ध इति शब्दस्य विधानं क्रियते चेद् यूना इति शब्दस्य अत्र न विचारः स्यात् तर्हि गर्गश्च गार्ग्यश्च अत्रापि एकशेषः स्यात् एतेषु स्थलेषु एकशेषः न भवेन्नाम अस्माद्धेतोः अत्र वृद्ध इति शब्दस्यापि सूत्रे उल्लेखः यूना इति शब्दस्यापि उल्लेखः तल्लक्षणः इति न भवेत् चेत् तर्हि भागवित्तिश्च भागवित्तिकौ वित्तिकश्च अत्रापि दोषः भवति। भागवित्तिशब्दः तद् भागवित्तस्य गोत्रापत्यं भागवित्ति अत इय इति सूत्रेण अत्र इय प्रत्ययः भागवित्ते सौवीरस्य अपत्यं युवा कुत्सितः भागवित्तिकः अत्र एकं सूत्रं वर्तते वृद्धाठक् सौवीरेषु अनेन अत्र ठक् पत्र प्रत्ययः अनन्तरं तस्य को इति आदेशः भवति तेन भागवित्तिकः इति भवति। अत्र वैरूप्यं तु वर्तते किन्तु भागवित्तिः इत्यत्र युवप्रत्यय गोत्रप्रत्ययकृतवैरूप्यं वर्तते किन्तु भागवित्तिकः इत्यत्र युवप्रत्ययकृतं वैरूप्यं नास्ति
अभी तो ठक् ठक् प्रत्यय कृतम वैरूप्यम विद्यते फलतः अत्र एकशेषः न भवति। एवम् अत्र भाग इति विचार एवमेव तत्र वैरूप्य विषय कृत्स्नम वैरूप्यम कृत्स्नम वैरूप्यम अर्थात तयोः यद् वैरूप्यम वर्तते तत् प्रत्यय कृतम कृत्स्नम वैरूप्यम भवेत्। कृत्स्नम इति निश्चेदुच्यते गार्ग्यश्च वात्स्यायनश्च गार्गवात्स्यायनौ अत्रापि तत्र एकशेषः अत्र प्रकृतिकृत वैरूप्यं वर्तते प्रत्ययकृतं वैरूप्यं नास्ति इति कृत्वा अत्रापि एकशेषः अनुभवति। एवं रीत्या एतस्य सूत्रस्य व्याख्यानं भवति। अत्र भाष्यकारः एतस्मिन् विषये विचारयति यत् शास्त्रे उभयगतिरिह भवति इति कश्चन नियमः तेन वृद्धशब्देन यथा पौत्रप्रवृत्तिवृद्धसंज्ञं भवति इत्यस्य ग्रहणं क्रियते तथैव वयोवाचिनापि वृद्धशब्दस्य युवशब्दस्य ग्रहणं कृतं भवेत्। का हानि अत्रोच्यते चेत् अत्र वयः कृतं वैरूप्यम् अत्र गृह्येत यः स्वरूपं गृह्येत तर्हि अजश्च वर्करश्च अश्वश्च किशोरश्च पुष्टश्च कर्भश्च। अत्र अजशब्दः प्रौढस्य छागस्य बोधकः वर्कर शब्दश्च यूनः छागस्य बोधकः। अधुना वर्कर इति शब्दः एव लोके बकरा इति शब्दे प्रयुज्यते। बकरा इति शब्दः वर्कर शब्दस्यैव तत्र तत्समः तत्सम शब्दः वर्तते। अजस्य वर्करस्य चरित्र अजिति शब्देन वृद्धस्य छागस्य ग्रहणम् अजस्य एवमेव वर्कर इति शब्देन यूनः छागस्य ग्रहणम् फलतः अत्र अजस्य वर्करस्य इति विषये एकशेषति अजौ इति रूपं कथं न भवति। एवम् अश्वश्च किशोरश्च अश्वः यः प्रौढः वर्तते सः अश्वः यश्च तत्र किशोरः लघुवयस्कः यः अश्वः सः किशोर इति पदेन उच्यते। अनयोः अपि वयसः कृतवैलक्षण्यं वर्तते फलतः अत्रापि एकशेषः भवेत्। पुष्टश्च करभश्च उष्ट इति शब्देन वृद्धस्य उष्टस्य ग्रहणं करव इति पदेन तत्र लघुवयस्कस्य उष्टस्य ग्रहणम् अत्रापि एकशेषे सति उष्ट्रौ इति रूपं कथं न भवति इति प्रश्नः। यदा शास्त्रे उभयगति भवति तदा अत्रापि स्यात् एतस्य समाधानं वदति भाष्यकारः तल्लक्षणश्चेदे विशेष इत्युच्यते न चात्र तल्लक्षण एव विशेष अर्थात अत्र वृद्धि इति पदेन पारिभाषिक वृद्ध शब्द गृह्यते युव शब्दोपि तादृश पारिभाषिक एव गृह्यते। अपत्य प्रवृत्ति वृद्धम इति वृद्ध संज्ञा भवति यथा गोत्र संज्ञा भवति तथा वृद्ध संज्ञा भवति पूर्व वैयाकरणाः तत्र वृद्धसंज्ञा अपत्यप्रवृत्तीनां तत्र कृता वर्तते। एवमेव तत्र युवसंज्ञापि भवति जीवति तु वंशे युवा इति सूत्रेण किन्तु अत्र
वैलक्षणम यद भवति तत् प्रकृति कृत वैलक्षण्यम नास्ति अपितु प्रत्यय कृतम वैलक्षण्यम भवति चेत विशेष तल्लक्षणश्चेद विशेष सा विशेष तल्लक्षणस्य तल्लक्षण अर्थात वृद्ध प्रत्ययान्तः युव प्रत्ययान्तः यह शब्द तत्रैव वैलक्षण्यम तादृशस्य तादृशं वैलक्षणमत्र नास्ति इति कृत्वा अत्र एक शेष विधानम् न भवति। एतस्य समाधानस्य विषयेपि कश्चन आक्षेपः भवति तल्लक्षण एव विशेषः यत् समानायाम् आकृतौ शब्दभेदः अर्थात समानायाम आकृतौ शब्द वेधा यत्र भवति तद् लक्षणस्य विशेषः अत्र तु समान आकृतिर नास्ति यथा गार्ग्यश्च गार्ग्यायणश्च अत्र प्रकृति कृत समानत्वं आकृतौ वर्तते अस्मात् देतोः तत्र तल्लक्षणस्य यदि विशेषश्च तस्य सब स्वरूपं भवितुम् अर्हेत् अत्र कृतम् अत्र तु वय तत्र वृद्ध इत्यनेन अधिक वय विशिष्ट युव इत्यनेन तदपेक्षया न्यून वय विशिष्ट एव रूपेण ज्ञाने सति तत्र तु एक शेषस्य विधानं भवितुम् अर्हति अत्र अतएव एतस्य समाधानम् यथा अस्माभिः पूर्वोक्तं भ्रातृपुत्रौ सुहृद्रव्याम् इत्येव कृतं वर्तते अतः इयं जिज्ञासा प्रश्नो वा अनुत्तरितः एव अत्र भाष्यकारेण त्यक्तः एतस्य समाधानम् अगर यतोहि एवं भूतः एव प्रश्नः एतस्य अनन्तरं यानि सूत्राणि तत्रापि एतादृशी जिज्ञासा प्रश्नो उत्थापितः एतेषां समेषां प्रश्नानां समाधानं भ्रातृपुत्रौ सुश्रीद्विहितृभ्याम् इति सूत्रे व्याख्यानावसरे विहितं वर्तते। अतएव भाष्यकारः एतस्य किमपि उत्तरं समाधानं वा न प्रस्तुतवान् किन्तु समाधानं तदेव अत्र वैलक्षण्यं प्रत्ययकृतम् अन्यकृतं वा न गृह्यते अपि तु गोत्रप्रत्ययान्तकृतं युवप्रत्ययान्तकृतं यद्वैलक्षण्यं तदेव गृह्यते अतः तल्लक्षणश्चेदेव विशेषः इत्यस्य असङ्घटकत्वात् या असङ्घटनात् अत्र एकशेषः न प्रभवति इति समाधानं जायते। अनन्तरं सूत्रं वर्तते स्त्री पुंवच्च अर्थात यत्र स्त्री शब्दः स्त्री प्रत्ययान्त शब्दः वर्तते पुल्लिंग शब्दः वर्तते तत्र अत्रापि स्त्री वृद्धा भवेत् अथ च युवान तत्र युवा पुरुषः भवेत् अनयोः मध्ये तत्र वृद्धा स्त्री शिष्यते तस्य च पुंवद्भावः भवति इति सूत्रस्य तात्पर्यम् एतस्य सूत्रस्य वृत्तिरति यूना सहोक्तौ वृद्धा स्त्री शिष्यते तदर्थश्च पुंवत् एतस्य प्रयोगः भवति गार्गी च गार्ग्यायणौ च इति गर्गः एवं रूपेण एतस्य स्वरूपं भवति अत्र बहुवचनं यतोहि गार्गी इति एक वचनान्तरशब्दः गार्गौ द्विवचनान्तरशब्दम् आहत्य तत्र बहुत्वं सिद्ध्यति इति कृत्वा गर्गः इति बहुवचनम् अत्र यतो हि अत्र पुंवद्भावः भवति अतः अत्र गार्ग्य
यतो हि गार्गी च गार्गायणौ च। अत्र गार्ग इति शब्दः सिद्ध्यति, तत्र ऐस्त्रियाम् इत्यनुवर्तमाने अयोषित सूत्राणि यकारस्य य इत्यस्य लुक् भवति, तेन गर्ग इति शब्दः सिद्ध्यति। बहुतव्यक्षायां जसि कृते सति गर्गाः इति रूपं जायते। वृद्धो यूना तल्लक्षणश्चेदे विशेष इति संपूर्णं सूत्रं अत्र अनुवर्तते। स्त्री पुंवच्य इति सूत्र, अतएव एतस्य स्वरूपं सिद्ध्यति। अत्रापि कश्चन विचारः, भाष्यकारात्र आक्षिपति इदं सर्वेष्वेव स्त्रीग्रहणेषु विचार्यते। स्त्रीग्रहणेषु स्त्री प्रत्ययग्रहणं वा स्यात्, स्त्र्यर्थग्रहणं वा स्त्रीशब्दग्रहणं वा, यतो हि केवलं स्त्री पुंवच्च इति सूत्र केवलं स्त्री इति शब्दः लिखितः। अत्र स्त्री सामान्यस्य शब्दस्य कथनात् अत्र विकल्पाः भवन्ति। इदं सर्वेष्वेव स्त्रीग्रहणेषु विचार्यते, यतोहि सर्वेपि अत्र स्त्रीग्रहणाः ये तत्र विचाराः सन्ति सर्वत्र तेषां समेषाम् अत्र प्रातिर्भवति। तत्र स्त्री ग्रहणेषु अत्र पुंवद्भावः भवति, स्त्री ग्रहणेषु स्त्री प्रत्यय ग्रहणं वा स्यात्, केवलं स्त्री प्रत्ययान्तस्य ग्रहणं भवेत्, अथवा स्त्र्यर्थस्य ग्रहणं भवति, अथवा स्त्री शब्दस्यैव केवलं ग्रहणं भवति। अत्र स्त्री इति पदेन कस्य ग्रहणं करणीयम्? स्त्री प्रत्यन्तस्य ग्रहणं करणीयम्, स्त्र्यर्थस्य ग्रहणं करणीयम्, स्त्री शब्दस्य वा ग्रहणं करणीयम् इति प्रश्नः भवति। भाष्यकारः कथयति किं चातः, अनेन किं कस्यापि ग्रहणं वा भवेत्, अथवा कस्य ग्रहणे वा कः दोषः कश्च गुणः इत्यपि विचारः भवितुमर्हति। तत्र क्रमशः विचारः प्रवर्तते। यदि प्रत्ययग्रहणं वा शब्दग्रहणं वा गार्गी च गार्ग्याणौ च इति गर्गाः, केन यः शब्दो न श्रूयते औस्त्रियाम् इति हि लुगुच्यते, ये च गार्गी च गार्ग्याणौ च इति गर्गान् पश्य तस्मात् च सो न पुंस इति दत्तं न प्राप्नोति, अथाथ ग्रहणं दोषो न भवति। यदि प्रत्ययग्रहणं वा स्त्री शब्द ग्रहणं वा क्रियते तत्र दोषः दीयते। स्त्र्यर्थ ग्रहणस्य तात्पर्यं किम्? यतो हि मुख्यतया विकल्पद्वयमेव, स्त्री प्रत्ययग्रहणं स्त्र्यर्थ ग्रहणं, स्त्री शब्द ग्रहण विषये तु यदा अनयोः ग्रहणं न स्यात् तदा स्त्री शब्दस्य विग्रहणं स्यात्, किन्तु स्त्री शब्द ग्रहणस्य विषये तादृशी स्थितिर्न भवितुमर्हति इति कृत्वा अत्र केवलं संप्राप्तत्वात् स्त्री शब्द ग्रहणम् इति विकल्पः तत्र दत्तः वर्तते। फलतः मुख्य विकल्पद्वयं यत्र विचारः भाष्यकारेण कृतः वर्तते स च प्रथमः विकल्पः स्त्रीप्रत्ययग्रहणं, द्वितीयः विकल्पः स्त्यर्थग्रहणम्। अत एव शब्दग्रहणमस्यापि अत्र ग्रहणं कृतं वर्तते। अत एव प्रश्नः, यदि प्रत्ययग्रहणं वा शब्दग्रहणं वा गार्गी च गार्ग्याणौ च इति प्रथमः प्रयोगः, गार्गी च गार्ग्याणौ च इति गर्गाः एवं रूपेण अत्र एकशेषः भवति।
गार्गी इति गोत्र प्रत्यांत गार्ग्यायण इति अत्र युव प्रत्ययांत वृद्धो युवनात लक्षणश्चेदे विशेष इति संपूर्ण सूत्रम अनुवर्तते यथा पूर्वमस्माभिः उक्तम्। अत्र अत्र गर्गा इति भवति प्रश्न भवति अत्र गर्गा इति उच्यते गार्ग्या इति कथनीयम् कदम अत्र गर्गा इति प्राप्ति भवति उच्यते ऐस्त्रियाम् इति लुगुच्यते ऐस्त्रियाम् इति सूत्रेण यय प्रत्ययस्य लुकि सति गर्गा इति भवति यतो हि अत्र पुंवद् भावः भवति कुंद भावे सति ऐस्त्रियाम् इति सूत्रेण बहुत विवक्षायाम अस्त्रियाम सूत्रेण यय प्रत्ययस्य लोप क्रियते लुक् भवति तो लुक सत्वात् अत्र यकारस्य श्रवणं न भवति अतः गर्गा भवति। इह च गार्गी च गार्ग्याणौ च गर्गान् पश्य इत्यत्रापि एकः दोषः भवति कः दोषः यतो हि गर्ग शब्दः अत्र स्त्री प्रत्ययान्तः गार्गी इति शब्दस्य इति गार्गी शिष्यते यूना सह उक्ता वृद्धा स्त्री शिष्यते वृद्धा इति वृद्ध प्रत्ययान्तः स्त्री तो गार्गी इति वृद्ध प्रत्ययान्तः स्त्री स्त्रीलिङ्गः शब्दः वर्तते स एव अत्र तस्यैव विशेषः स्यात् पुंवद्भावे सति अत्र स्त्रीत्वं तु वर्तते एव इति कृत्वा तस्माच्च सोनापुंसितेन शससकारस्य नत्वं न स्यात् किन्तु अत्र नत्वं वर्तते तस्माच्च सोनापुंसि नत्वं न प्राप्नोति अयं दोषः स्त्री प्रत्ययग्रहणविषये। अतः स्त्र्यर्थग्रहणं करणीयं यदा स्त्र्यर्थग्रहणं क्रियते तर्हि शब्दः पुल्लिङ्गः अर्थः तत्र स्त्री वर्तते इति कृत्वा अत्र दोषः न भवति एवं समाधानम् अत्र उच्यते यथा न दोषस्तथा अर्थात् अत्र स्त्री प्रत्ययान्तस्य ग्रहणं न भवतु अपि तु स्त्रर्थस्य ग्रहणं भवतु अथवा स्त्रीशब्देन स्त्रर्थस्य ग्रहणं क्रियते। पुनः प्रश्नः भवति यः प्रश्नः वृद्धियूनात्तलक्षणश्चेदे विशेषः इति सूत्रे उत्थापितः स एव प्रश्नः अत्रापि उच्यते इह कस्मान् न भवति अजा च वर्करश्च वडवा च किशोरश्च उष्ट्री च गर्भश्चेत् अजत्वजाति विशिष्टा अज वडवत्वजाति विशिष्टा स्त्री वडवा अथवा तत्र अश्वत्वजाति विशिष्टा स्त्री अत्र अश्व इति शब्दस्य वडवा इति आदेशः भवति अतैव स्त्री वडवा उच्यते अश्वा इति नोच्यते। किशोरश्च उष्ट्री च गर्भश्च उष्ट्रत्वजाति विशिष्टा स्त्री उष्ट्री यतो हि अत्र वृद्धयूना तलक्षणश्चेदे विशेष इति संपूर्णं सूत्रम् अनुवर्तते तेन यथा तत्र दोषः अजश्च वर्करश्च इति उभयोः पुल्लिङ्गयोः आदाय वर्तते तथैव अत्र एकः शब्दः स्त्रीलिङ्गः अपरश्च पुल्लिङ्गः तयोरादाय अत्र प्रश्नः तौ आदाय अजा च वर्करश्च वडवा च किशोरश्च उष्ट्री च गर्भश्च एवम् अत्र कथम् एकशेषः न प्रवर्तते अत्रापि उच्यते तल्लक्षणश्चेदे विशेष इत्युच्यते अर्थात् वृद्धयूना तल्लक्षणश्चेदे विशेष इति सम्पूर्णं सूत्रानुवर्तते वैलक्षण्य अत्र तल्लक्षणः नास्ति अत्रापि प्रकृतकृतवैरूप्यम्
न तत्र वर्तते। वैरूप्यम छात्र युव प्रत्ययकृतम वोत्र प्रत्ययकृतम विवक्षितम अस्ति तन्नास्ति इति कृत्वा अत्र एतत् सूत्रस्य प्रवृत्तिर्भवति। तत्रापि उच्यते तल्लक्षणस्य विशेष इत्युच्यते न छात्र तल्लक्षणे विशेषः एव समाधानमितम् अन्यत् अग्रे उच्यते तल्लक्षणे एव विशेषः यत् समानायाम् आकृतौ शब्दभेदः। तल्लक्षण तल्लक्षणे विशेषः तल्लक्षणे विशेषः इत्यस्य तत्र हेतुता तत्रैव सिद्ध्यति यत् समाना आकृति हो तो समानायाम् आकृतौ शब्दभेदः तत्र वैलक्षण्यं तथा क्रियते। अतः तु भिन्नाकृतिः वर्तते तो भिन्नाकृति विषये तल्लक्षण इति व्यवहारः नास्ति इति कृत्वा अत्र न दोषः कथनीयः। एवं रूपेण पुनः प्रश्न उत्थापितः यस्मिन् विषये पूर्वं चर्चा कृता आसीत्। अधुना अपरं सूत्रं वर्तते एकशेषबोधकं पुमान् स्त्रिया। पुमान् स्त्रिया इत्यस्यापि सूत्रस्य तथा विचारः वर्तते यथा एवं किमपि वाक्यं वर्तते स्त्रिया सह उक्तौ पुमान् शिष्यते तल्लक्षण एव विशेषश्चेत् इति सूत्रस्य वृत्ति। प्रयोगश्च वर्तते हंसी च हंसश्च इति हंसौ। अत्र हंसी इति स्त्रीलिङ्गः शब्दः हंसः इति पुल्लिङ्गः शब्दः उभयोः हंसी च हंसश्च इत्युक्तौ अत्र पुमान् स्त्री इति सूत्रेण अत्र पुमान् शिष्यते अतः हंस शब्दः शिष्यते तेन द्वितीयवक्ष्यां द्विवचनं द्विवचनस्य विधाने सति हंस इति रूपं निष्वर्त्यते। अत्रापि वैलक्षणं यद्वर्तते तत्र अत्रापि यद् वैरूप्यं तत्र कथं वर्तते पुंस्तत्व स्त्रीत्व मातृकृत वैरूप्यम् अत्र विलक्षणं वर्तते। पुंस्त्व स्त्रीत्व मातृकृत वैरूप्यं सः स्त्रीत्वं पुंस्तं वा लक्षणं वैरूप्यकारकं वर्तते यस्मिन् तत्र अत्र विशेषः स्त्रीत्व स्त्रीत्व पुंस्त्व मातृकृत वैरूप्यम् अत्र गृह्यते यतो हि अस्य स्त्री पुंवत् इति सूत्रे भी तथैव आसीत् तत्रापि स्त्रीत्व कृत वैरूप्यं पुं कृत वैरूप्यं पुमान् स्त्रिया इति तथैव अत्र वर्तते तथैव अत्रापि स्वीकरणीयम्। अतएव हंसश्च हंसी च इत्यत्र अत एव अत्र स्वरूपाणाम् एकशेषे विभक्ति सूत्रेण अत्र एकशेषः न भवति लिङ्गकृत वैरूप्यस्य तत्र सत्त्वात् स्त्रीत्व पुंस्तकृत वैरूप्यादेव स्वरूपाणाम् एकशेष विभक्ति सूत्रस्य प्राप्तिर्न भवति। यद्यपि अत्र इयम् स्थितिः यथा मातृशब्दः जननीवाचि सौ स्त्रीलिङ्गः प्रमातृवाचि यः मातृशब्दः सः पुल्लिङ्गः जननीवाचकपरिक्षेत्रवाचकयोः मातृशब्दयोः अत्र अनेन एकशेषस्य कथम् अत्र एकशेषः न भवति एतस्य किम् उत्तरं स्यात्। यतो हि अत्रापि वैरूप्यं स्त्रीत्व पुंकृत वैरूप्यं वर्तते इति कृत्वा यथा हंसश्च हंसी च हंसश्च इति स्थितिः तथैव माता च
माता च इत्यत्रापि भवेन्नाम। तत्र एतस्य उत्तरं भवति यतो हि अत्र स्वरूपाणामेषेषु विभक्तो इति सूत्रस्यापि अनुवृत्तिर्भवति एतेषु सूत्रेषु। तो विभक्तौ यानि स्वरूपाण्येव दृष्टानि इति स्थिति अत्रापि लभ्यते। फलतः औ जसादिषु वैरूप्यस्य दर्शनात् अत्र अनेन सूत्रेणापि एकशेषः अनुभवति, एतस्य समाधानं जायते। अत्र भाष्यकारः किं विचारयति, कीदृशं व्याख्यानं भाष्यकारस्य वर्तते इत्तावत् विचार्यते। इह कस्मान्न भवति हंसश्च वरटा च कच्छपश्च दुलिश्च ऋष्यश्च लोहिच्चेति। हंसश्च वरटा च, हंस इत्येतेन हर्ष, वरट शब्देन तत्र हंसी इत्यस्य ग्रहणं, वरटा वरटा तपस्वनी वरटा इति प्रयोगः नैषधकारेण वरटा तपस्वनी एवं रूपेण तत्र दत्तं वर्तते प्रयोगः, प्रयोगं तत् प्रयोगः दत्तः वर्तते। तो हंसस्य वरटा च कच्छपश्च दुलिश्च एवमेव तत्र कच्छपस्य स्त्रियः कृते दुलिः इति प्रयोगः भवति, ऋष्यश्च रोहिच्च। ऋष्य इति शब्दः मृगविशेषस्य अभिवाचकः वर्तते, रोहिच्च इति कथने तस्य स्त्री रोहित इत्यस्य वाचिकः भवति, तत्र एव रोहित इति शब्दः तस्य वाचकः भवति। ऋष्यश्च रोहिच्च अत्रापि एकशेषः करणीयः, यतो हि अत्रापि यद् वैरूप्यं नहीं एवं तनास्त, तो वैरूप विषय चर्चा नास्त, सामान्य न प्रश्न कथम अत्र एक शेष अनुभव, एक शब्द पुल्लिंग एक स्त्रीलिंग उभावपि शब्द हंसत्व जातिवाचकस्यैव व्यक्ति विशेषस्य बोधक वर्तेते हंसश्च वरटाचे तथैव इति कश्यपश्च दुलिश्च ऋष्यश्च लुभोहिच्च इत्यत्रापि विद्यते। अतः अत्रापि एकशेषः विधातव्यः इति प्रश्नः। उत्तरं किमस्य वर्तते, तल्लक्षणश्चेदेव विशेष इत्युच्यते, अत्रापि तल्लक्षणः नास्ति। तल्लक्षणः अर्थात् वैरूप्यम्, तल्लक्षणं वैरूप्यं स्यात्, तादृशं वैरूप्यम् अत्र नास्ति। अत्र तु प्रकृतिकृतवैरूप्यं विद्यते, पुंस्तु स्त्रीत्वकृतवैरूप्यं नास्ति। कच्छपश्च दुलिश्च उभयोरपि चेत् कच्छपश्च कच्छपी च इति भवेत्, हंसश्च हंसी च इति भवेत्, ऋष्यश्च ऋषी च इति भवेत्। तदा पुमान स्त्री इति सूत्रेण अत्र एकशेषस्य अतेव विचार्यैव एते प्रयोगः अत्र उपस्थापितः भगवता भाष्यकारेण, हंसश्च वरटाच कच्छपश्च दुलिश्च ऋष्यश्च रोहिच्च। अत्र वैरूप्यमस्ति किन्तु प्रकृतिकृतवैरूप्यं मुख्यं वैरूप्यम्। अत्र स्त्रीत्वकृतपुंस्त्वकृतवैरूप्यं नास्ति, यद्यपि तदपि विद्यते इति वक्तुं शक्यते, यथा हंसश्च वरटा च। अत्र हंस इति शब्दः पुल्लिङ्गः, वरटा इति शब्दः स्त्रीलिङ्गः, तदपेक्षया प्रकृतिकृतवैरूप्यम् अधिकं वर्तते इति कृत्वा एतत्सूत्रस्य प्रवृत्तिर्न भवति। अत एव भाष्यकारेण समाधानं दत्तं, तल्लक्षणश्चेदेव विशेष इत्युच्यते, चेत्
तल्लक्षण एव विशेष एव कारेण अत्र अर्थात अत्र एव कारेण तद व्यतिरिक्तस्य प्रकृतिकृत वैरूप्यस्य अत्र प्रतीतिर्भवति इति कृत्वा एतत् सूत्रस्य विजयते एतदेव वैलक्षण्यमस्ति यद्यपि भाष्यकार तथा समाधादाति पुनरपि तल्लक्षण विशेष यत् समानायाम आकृत अत्र तु भिन्नाकृति वर्तते न तु समानाकृति अतः तल्लक्षण एव विशेष इति यः हेतु सह तृण प्रवर्तते इति समाधानम् अत्रापि भगवता भाष्यकारेण प्रयुक्तम् तस्य समाधानं तु अत्र नोक्तं केवलं प्रश्न उत्थापितः यथा पूर्वम् अस्माभिः उक्तम् एतत् सूत्रं भ्रातृवृत्रौ सुहृत्सिन्धुनेत्रभ्याम् इति सूत्रस्य व्याख्याने भगवता भाष्यकारेण प्रदत्तं वर्तते अत एव वृद्धयूना तल्लक्षणस्य यदेव विशेषः इति सूत्रेऽपि सः प्रश्नः उत्थापितः स्त्री पुंवच्च इति सूत्रेऽपि उत्थापितः पुमान् स्त्रिय इति सूत्रेऽपि उत्थापितः प्रश्नः त्रिषु सूत्रेषु तथैव उत्थापितः समाधानं तु न कृतं वर्तते एतस्य उत्तरं तत्र भ्रातृपुत्रौ सुहृत्सिन्धुनेत्रभ्याम् इति सूत्रे भगवान् भाष्यकारः एतस्य सूत्रस्य अपि व्याख्यानम् अधुना समापतति भ्रातृपुत्रौ स्वश्रीधुहितृभ्याम् अर्थात् स्वश्रीधुहितृभ्याम् सह उक्तौ भ्रातृपुत्रौ भ्रातृपुत्रौ शिष्येते इति एतस्य सूत्रस्य अर्थ भवति स्वश्री दुहित्रभ्याम सहोक्तौ क्रमात् भ्रातृपुत्रौ शिष्ये यद्यपि एतस्य सूत्रस्य आवश्यकता न प्रतीयते पुमान् स्त्रिया इति सूत्रेणैव अत्र एक शेषा स्यात् यतो हि स्वश्री शब्दा दुहित्र शब्दा उभौ अपि शब्दौ नित्य स्त्रीलिङ्गौ वर्ते एवमेव भ्रातृशब्दः पुत्रशब्दः नित्यपुल्लिङ्गौ भवतः अतः अत्र भ्राता च स्वशा च पुत्रश्च दुहिता च इति विग्रहे उमान् स्त्रिया इति सूत्रेणैव एकशेषः स्यात् किमेतस्य सूत्रस्य प्रयोजनम् इति शङ्कायाः अवकाशः भवति समाधानम् अत्र किं स्यात् समाधानम् एतस्य वर्तते यत् तत् तल्लक्षणश्चेदे विशेष इत्येव यतोहि तत्र स्त्रीत्वकृतं पुंस्तुकृतं वैरूप्यं ग्रहणीयं भवति अत्र तु प्रकृतिकृतवैरूप्यम् अधिकं भाषते अस्माद्धेतोः अत्र पुमान् स्त्री इति सूत्रस्य प्राप्तिः न कथमपि भवितुमर्हति फलतः तत्र एकदेशविधानाय भ्रातृपुत्रौ सुहृत्सिन्धुभ्याम् इति सूत्रम् आवश्यकं भवति यथा संख्यमनुदेशः समानाम् इति सूत्रम् अत्र प्रवर्तते तेन भ्रातृपदेन स्वश्रीपदेन अत्र विग्रहप्रदर्शनं भवति तत्रैव च एकशेषस्य विधानम् अत्र एनन सूत्रेण भवति एवं पुत्रशब्देन दुहितृशब्दस्य योगः भवति अत एव उदाहरणत्वेन भ्राता च स्वसा च इति भ्रातरौ पुत्रस्य दुहिता च इति पुत्रौ एवं रूपेण दत्तं वर्तते उमान् स्त्रिया इत्यस्य सूत्रस्य अत्र अनुवृत्तिर्भवति एवं रीत्या एतस्य सूत्रस्य अर्थः सम्पद्यते
काशिकाकार है तस्मिन् सूत्रे तत्र सम्यक विचारं प्रस्तौति। सः कथयति यथा संख्यं भ्रातृपुत्रौ शब्दौ शिष्येते सहवचने स्वश्रुतेभ्यां स्वस्रा सहवचने भ्रातृशब्दः शिष्यते भ्राता च स्वस्रा च भ्रातरौ द्वित्रा सहवचने पुत्रशब्दः शिष्यते पुत्रश्च द्विता च इति पुत्रौ। एवं सम्यक्तया पृथक् पृथक्तया व्याख्यानम् एतस्य सूत्रस्य काशिकाकारेण सम्यक्तया विहितम्। भगवान भाष्यकार अत्र किं वक्ति इति विचारणीयमस्ति। अत्र प्रथमः एव प्रश्नः उत्थापितः यः प्रश्नः अस्माभिः उत्थाय समाहितः स एव प्रश्नः अत्र तत्र भाष्यकारेण उत्थापितः। किमर्थम् इदमुच्यते न पुमान् स्त्रिया इत्येव सिद्धम्। अर्थात् अत्र पुमान् स्त्रिया इति सूत्रेणैव अत्र एकशेषः स्यात्। एतत्सूत्रं नारम्भणीयम् इत्यर्थः आवश्यकता एव नास्ति तस्य सूत्रस्य। भाष्यकारः कथे न सिद्ध्यति। कथं न सिद्ध्यति? तल्लक्षणश्चेदेव विशेष इत्युच्यते न चात्र तल्लक्षण एव विशेषः। तल्लक्षणश्चेत् यतो यत्र एव कारः वर्तते तल्लक्षणः स्त्रीत्वलक्षणः पुंस्त्वलक्षणः विशेषः भवेत्। सः विशेषः अत्र अस्ति किन्तु एव कारः तदपेक्षया प्रकृतिकृत अपि वैलक्षण्यं वर्तते। तो प्रकृतिकृत वैलक्षणस्य अधिकस्य सत्वात् उमानि स्त्रिया इति सूत्रस्य प्रवृत्तित्वं भवति मर्यते। फलतः तदर्थम् एतत् सूत्रं वर्तते। तलक्षणस्य यदि विशेषः इत्युच्यते न चात्र तल्लक्षण एव विशेषः। तल्लक्षणः एव विशेषः अत्र नास्ति यतोहि वैरु तत्र तद्भिन्न लक्षणोपि वैरूप्यं लक्षणमपि वैरूप्यम् अत्र वर्तते प्रकृतिकृतवैरूप्यम्। अतः पुमान् स्त्रिया इति सूत्रस्य प्रवृत्तिर्न भवति। अत्रापि यद्यपि भाष्यकारः कथयति तल्लक्षणे विशेषः यत् समानयमाकृतौ शब्दभेदः यत् समानयमाकृतौ शब्दभेदः भवति तत्रैव अयं तल्लक्षण इति विशेषः प्रवर्तते। यत् समानायाम् अर्थात् एकापत्यत्वं नाम समानाकृतिः। अत्र एतस्य व्याख्यानं कैयटः कथयति एकापत्यत्वं नाम समानाकृतिः समानायमाकृतौ। एकापत्यत्वं केवलम् इति वृद्धयून इति सूत्रविषये एतस्य व्याख्यानं सम्भवति। स्त्रीपुंवच्च इत्यस्यापि विषये यत् समानाकृतौ इति यत् समानायाम् इत्यपि एकापत्यत्वं नाम समानाकृतिः इति व्यवहारः भवितुम् अर्हति। किन्तु पुमान् स्त्रिया इति विषये भ्रातृपितृसुहृदेत्रभ्याम् इति विषये एतद् व्याख्यानं न रुचिकरम्। तो बाहुल्येन व्यपदेशा भवन्ति इति कृत्वा अत तत्र कैयटेन तथा व्याख्यातम्। अतः सर्वथा असमीचीनं तद्व्याख्यानं नास्ति इति वक्तुं शक्यते। एवं भूतः प्रश्नः यः उत्थापिता भगवता भाष्यकारेण मृद्योनत्तलक्षणश्चेदेव विशेषा इति सूत्रे श्रीपुंवच्च इति सूत्रे पुमान् स्त्रिया इति सूत्रे भ्रातृपुत्रौ स्वश्रीधृतृभ्याम् इति सूत्रे यत् तल्लक्षण एव विशेषा यत् समानाकृतौ शब्दभेदः इति यः प्रश्नः एतस्य समाधानं विदधाति। एवं तर्हि सिद्धे सति यत् इमं योगं शास्ति तज्ज्ञापयति आचार्यः
यत्र ऊर्ध्वं प्रकृतेः स्यात् तल्लक्षण ए विशेषः तत्र एकदेशः इति समाधान। किं तात्पर्यम् एतस्य? एवं तर्हि सिद्धे सति यत् इमं योगं शास्ति। यद्यपि तल्लक्षणस्य विशेषः इत्यनेनैव सर्वं समाहितं भवति, फलतः तथापि प्रकृतेः यत्र यत्र प्रकृतेः ऊर्ध्वं प्रकृतिकृत यत् सारूप्यम् अस्ति तत् ऊर्ध्वं कुत्रापि अपत्य प्रत्यय कृतं वैरूप्यं क्वचित् स्त्रीत्व पुंस्त कृत वैरूप्यं क्वचिच्च तत्तत् शब्द स्वरूपमादाय तत्कृत वैरूप्यं यद् वर्तते तल लक्षणः एव विशेषः उक्तः वर्तते तादृशः तत्र एकदेशः भवति। तत्र एकदेशस्य तत्र तत्र निषेधः न भवति। अत्र कैयटः एतस्य व्याख्यानं विदधाति यत्र एका प्रकृतिप्रत्ययः अन्यत्तु वैरूप्यं, यत्र प्रकृति प्रत्यय प्रकृतिः एका वैरूप्यम् अन्यद् भवति तत्र एकशेषः भवति इति ऊर्ध्वमित्यं तदानीं सर्वनित्यम् इत्येतद् वर्जयित्वा सर्वत्र स्वरूपाणाम् इत्यस्य अनुवृत्त्या आश्रयणात् यथोक्तार्थलाभः। तदानीं सर्वनित्यं केवलम् अत्र स्वरूपाणां विशेषयुक्त इत्यस्य प्रवृत्तिर्न भवति, अन्यत्र सर्वत्र अनुवृत्तिर्भवति इति सर्वेषु सूत्रेषु। फलतः अत्रैव अर्थः एतत्सूत्रं लिङ्गम् एतदर्थमेव एतत्सूत्रं वर्तते। पदान्तर्गम्येऽपि तल्लक्षणविशेषे पुमान् स्त्रिया इति एकशेषो भवति। पदान्तर्गम्ये पुमान् स्त्रिया इत्यत्र पदान्तर्गम्येऽपि तत्र एकशेषः भवति, यथा गौश्चायं गौश्चेयम् इत्यादौ गावौ चरतः इत्यत्रापि तथा अन्वयः भवति। किन्तु अत्र गौश्चायं गौश्चेयम् इत्यत्र पुमान् स्त्रिया इत्यपेक्षा स्वरूपाणि इति स्त्रीणापि भवितुमर्हति, यतो हि एभुक्तानि स्वरूपाण्येव दृष्टानि। तथापि तत्र प्रत्यपदोक्तत्वात् पुमान् स्त्रिया इति सूत्रेण अत्र एकशेषः करणीयः। अग्रे अत्र विचारः भवति यत् भाष्यकारः यत् कथयति एवं तर्हि सिद्धे सति यदिमं योगं शास्त्र ज्ञापयति आचार्य यत्रोर्धं प्रकृते स्यात् तल्लक्षण एव विशेषः तत्र एकशेषो भवति। एतस्य ज्ञापनस्य प्रयोजनं किमस्ति इति प्रश्नः। उच्यते हंसश्च वरटा च कच्छपश्च धूलिश्च ऋष्यश्च रोहिश्च अत्र एकशेषः न भवति। कथं न भवति एकशेषः? यतो हि अत्र प्रकृतिकृत वैरूप्यं वर्तते, प्रकृतिकृत वैरूप्यस्य सत्त्वात् अत्र एकशेषः न भवति। तल्लक्षणश्चेदे विशेषः इत्यस्य तात्पर्यं सत्त्वतः पूर्वयोः योगयोः भूयान् परिहारः। पूर्वयोगयोः अर्थात् तत्र वृद्धयौना इति सूत्रस्य विषये, श्रीपुंवच्च इति सूत्रस्य विषये परिहारः तत्र वर्तते। तद् पूर्वयोः द्विवचनस्य कथनं वर्तते, अर्थात् पुमान् स्त्रिया इत्यस्यापि चेत् क्रोडीकरणं स्यात्, तर्हि पूर्वेषु योगेषु इति कथनं स्यात्। तो पूर्वयोः योगयोः इति कथनं वर्तते, अत्र द्विवचनान्तं पदं भूयान् परिहारः कः? तत्र वृद्धिवर्तलक्षणस्य विशेषः इति सूत्रः इति सूत्रं स्त्रिपुंवच्च इति सूत्रे प्रवर्तते। फलतः तत्र गोत्रं यूना इति तावत् वृद्धो यूना इति गोत्रं यूनेति तावत् तयावत् ब्रूयात् गोत्रं यूना इति कथनीयं स्यात्।
किंतु उक्तम किं वर्तते वृद्धो यून अत्र गोत्रम यून इति कथनम कथम नास्ति। तत्र गोत्रम यून इति कृते सति तत्र सर्वो परिहार भवतु अर्हेत। पूर्वसूत्रे गोत्रस्य वृत्तम इति संज्ञा क्रियते। पूर्वसूत्रे इत्यस्य किं तात्पर्य पूर्वाचार्य कृत सूत्रे व्याकरणे तत्र अपत्य मंत्रहितं वृत्तम इति पौत्र प्रवृत्ते अपत्यस्य वृत्त संज्ञा कृता वर्तते। अतः वृद्ध शब्देन अपत्य प्रवृत्तिनां ग्रहणं भवति इति कृत्वा तत् गोत्रम यूना न कृतः वृद्ध यून इति कृतः इति तावत् विचारः समाधानं च भगवता भाष्यकारेण दत्तम्। इत्थं भूयान् विचारः अपरो वर्तते यस्मिन् एतस्मिन् सूत्रे तस्य विचारः श्वः भविता। भवतः सर्वान् प्रणम्य अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं। जयतु भारतम्।